हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे अष्टादशः सर्गः निवृत्तेतुक्रतौ तस्मिन् हयमेधे महात्मनः प्रतिगुह्यामराभागान् प्रतिजग्मुर्यथागतम् समाप्तदीक्षा नियमः पत्नीगणसमन्वितः प्रविवेश पुरीं राजा सभृत्या बलवाहनः यथार्हं पूजितास्तेन राज्ञा च पृथिवीश्वराः मुदिताः प्रययुर्देशान् प्रणम्य मुनिपुङ्गवम् श्रीमतां गच्छतां तेषां स्वगृहाणि पुरात्ततः बलानि राज्ञां शुभ्राणि च चकाशिरे गतेषु पृथिवीशेषु राजा दशरथः पुनः प्रविवेशा पुरीं श्रीमान् पुरस्कृत्य द्विजोत्तमान् शान्तया प्रययौ सार्धां ऋष्यशृङ्गः सुपूजितः अनुगम्या मानो राज्ञा च सानुयात् ेण धीमता एवम् विसृज्यतान् सर्वान् राजा सम्पूर्णमानसः उवास सुखितस्तत्र पुत्रोत्पत्तिं विचिन्तयन् ततो यज्ञे समाप्ते तु ऋतूनां षट् समत्ययुः ततश्च द्वादशे मासे चैत्रे नावमिके तिथौ नक्षत्रे दितिदैवत्ये, दैवत्ये स्वोच्छसंस्थेषु पञ्चसु ग्रहेषु कर्कटे लग्ने वाक्पता विन्दुना सह प्रोध्यमाने जगन्नाथम् सर्वलोकनमस्कृतं कौसल्या जनयद् रामं दिव्यलक्षणसंयुतं विष्णोरर्धं महाभागम् पुत्रमयीक्ष्वाकुनन्दनम् लोहिताक्षम् महाबाहुम् रक्तोष्ठम् दुन्दुभिस्वनम् कौसल्या शुशुभे तेन पुत्रेणामिततेजसा यथा वरेण देवानाम आदितिर वज्रपाणिना भरतो नामकैकेयं जज्ञे सत्यपराक्रमः साक्षात् विष्णुश्चतुर्भागः सर्वैः समुदितो गुणैः अथ लक्ष्मणशत्रुघ्नौ सुमित्रा जनयत्सुतौ वीरौ सर्वास्त्रकुशलौ विष्णोरर्द्ध समन्वितौ पुष्ये जातस्तु भरतो मीनलग्ने प्रसन्नधीः सार्पे जातौ तु सौमित्री कुलीरेभ्यु दितेरवौ राज्ञः पुत्रा महात्मानश्चत्वारो जग्जिरे पृथक् गुणवंतो नु रूपाश्च रुच्या प्रोष्ठपदोपमाः जगुः कलं च गन्धर्वा ननृतुश्चाप्सरोगणाः देवदुन्दुभयो नेदुः पुष्पवृष्टिश्च खात्पतत् उत्सवश्च महानासीद् अयोध्यायाम् जनाकुलः रथ्याश्च जनसंवाध नटनर्तकसङ्कुलाः गायनैश्च वीराविण्यो वादनैश्च तथा परैः विरेजुर् विपुलास्तत्र सर्वरत्नसमन्विताः प्रदोष्यांश्च ददौ राजा सूतमागदवन्दिनाम् ब्राह्मणेभ्यो ददौ वित्तम् गोधनानि सहस्रशः अतीत्यैकादशाहं तु नाम कर्म ज्येष्ठं रामं महात्मानं भरतं कैकयीसुतम् सौमित्रिं लक्ष्मणमिति शत्रुघ्नम् अपरं तथा वसिष्ठः परमप्रीतो नामानि कुरुते तदा ब्राह्मणान् भोजयामास पौरजानपदानपि अददद् ब्राह्मणानां च रत् ौघम् अमलम् बहू तेषाम् जन्मक्रियादीनि सर्वकर्माण्यकारयत् तेषाम् केतुरिव ज्येष्ठो रामो रतिकरः पितुः बभूव भूयो भूतानाम् स्वयं सम्मतः सर्वे वेदविदः शूराः सर्वे लोकहिते रताः सर्वे ज्ञानोपसम्पन्नाः सर्वे समुदिता गुणैः तेषामपि महातेज रामः सत्यपराक्रमः इष्टः सर्वस्य लोकस्य शशाङ्का इव निर्मलः गजस्कन्देष्वपृष्ठे च रथचर्यासु सम्मता हा धनुर्वेद्यच निरता हा पितु हो सुस्निग्धो लक्ष्मणो लक्ष्मीवर्धनः रामस्य लोकरामस्य भ्रातुर्ज्येष्ठस्य नित्यशः सर्वप्रियकरस्तस्य रामस्यापि शरीरतः मृष्ट अन्नम् उपानीतम् अश्नातिन हितं विना यदा हि हयमारूढो मृगयां याति राघवः लक्ष्मणो लक्ष्मिसम्पन्नो बहिः प्राण इवापरः न च तेन विना निद्रां लभते पुरुषोत्तमः अथैनं पृष्ठतोभ्येति सधनुः परिपालयन् भरतस्यापि शत्रुघ्नो लक्ष्मणा वरजो हि सः प्राणैः प्रियतरो नित्यम् तस्य चासीत् तथा प्रियः स चतुर्भिर्महाभागैः पुत्रैर्दशरथः प्रियैः बभूव परमप्रीतो देवैरिव पितामहः ते यदा ज्ञानसम्पन्नाः सर्वे समुदिता गुणैः ह्रीमन्तः कीर्तिमन्तश्च सर्वज्ञा दीर्घदर्शिनः तेषामेवं प्रभावानां सर्वेषां दीप्ततेजसाम् पिता दशरथो हृष्टो ब्रह्मा लोकाधिपो यथा ते चापि मनुजव्याघ्रा वैदिकाध्ययने रताः पितृशुश्रूषणरता धनुर्वेदे च निष्ठिताः अथ राजा दशरथस्तेषां दारक्रियां प्रति चिन्तयामासधर्मात्मा सोपाध्यायः सबान्धवः तस्य चिन्तय मानस्य मन्त्री मध्ये महात्मनः अभ्यागच्छन् महातेज विश्वामि त्रो महामुनि ही स राज्यो दर्शनाकांक्षी द्वाराध्यक्षानुवाच ह शीघ्रमाख्यातमां प्राप्तं कौशिकं गाधिनः सुतं तच्छ्रुत वचनं तस्य राज्ञो वेश्म प्रदु द्रुवुः सम्भ्रान्तमनसः सर्वे तेन वाक्येन चोदिताः ते गत्वा राजभवनं विश्वामिति ऋषिं तदा प्राप्तमावेदयामासुर्नृपायेक्ष्वा कवे तदा तेषाम् तद्वचनम् श्रुत्वा सुपुरोधाः समाहितः प्रत्युज्ज जगामसंहृष्टो ब्रह्माणामिव वासवः स दृष्ट्वा ज्वलितम् दीप्त्या तापसं शंशितव्रतम् प्रहृष्टवदनो राजा ततोर्घ्यम् उपहारयत् सा राज्ञः प्रति गृह्यात् अर्घ्यम् शास्त्रदृष्टेन कर्मणा कुशलम् चाव्ययम् चैव पर्यपृच्छन्नराधिपम् पुरे कोशे जनपदे बान्धवेषु सुहृत्सु च कुशलं कौशिको राज्ञः पर्यपृच्छत् सुधार्मिकः अपि ते सन्नताः सर्वे सामन्तरिपवो जिताः दैवं च मानुषं चैव कर्म ते साध्वनुष्ठितं वसिष्ठं च समागम्य कुशलं मुनिपुङ्गवः ऋषींश्च तान्यथान्यायं महाभाग उवाचः ते सर्वे मनसस्तस्य राज्ञो निवेशनम् विविशुः पूजितास्तेन निषेदुश्च यथार्हतः अथ हृष्टमनाराज विश्वामित्रम् महामुनिम् उवाच परमोदारो हृष्टस्तम् अभिपूजयन् यथा अमृतस्य यथा वर्षमनूदके यथा सदृशदारेषु जन्मा प्रजस्य वै प्रणष्टस्य यथा लाभो यथा हर्षो महोदयः तथैवागमनं मन्ये स्वागतं ते महामुने कं च ते परमं कामं करोमि किमु हर्षितः पात्राभूतोऽसि मे ब्रह्मन् दिष्टया प्राप्तोऽसि मानद अध्य मे सफलं जन्म जीवितं च सु जीवितम् यस्माद्विप्रेन्द्रमद्राक्षम् सुप्रभाता निशा मम पूर्वम् राजर्षिशब्देन तपसा द्योतितप्रभः ब्रह्म ऋषित्वम् अनुप्राप्तः पूज्योऽसि बहुधा मया तद् अद्भुतम् अभूत् विप्र पवित्रम् परमं मम शुभक्षेत्रगतश्चाहं तव प्रभो ब्रूहि यत् प्रार्थितम् तुभ्यम् गमनं प्रति इच्छाम्या अनुगृहीतोऽहम् त्वदर्थम् परिवृद्धये कार्यस्य न विमर्शम् च गन्तुमर्हसि सुव्रता कर्ता चाहम शेषेन दैवतम हि भवान मम मम चायम अनुप्राप्तो महान अभ्युदयो द्विज तवा गमनजः कृत् sno धर्मश्चानु तमो द्विज इति हृदयसुखं निशम्यवाक्यं सुखमात्मवता विनीतम् उक्तम् प्रतिता गुणयशा गुणैर्विशिष्टः परमऋषिः परमम् जगाम हर्षम् इति हृदयसुखं निशम्यवाक्यम् श्रुतिसुखमात्मवता विनीतमुक्तम् प्रथितगुणयशा गुणैर्विशिष्ठः परमऋषिः परमं जगाम हरिः ओम् श्रीगुरुभ्यो नमः हरिः ॐ इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे अष्टादशः सर्गः सम्पूर्णम्